ఓం మహాగణాధిపతయే నమ ఓం శ్రీ మహా సరస్వతయే నమ ఈరోజు వీడియోలో అపరాజిత స్తోత్రం చదువుకుందాం దుర్గా మహత్య అంతర్గతం नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्ये धात्र्ये नमो नमः ज्योत्स्नाये चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतावृध्यै सिद्धे कुर्मो नमो नमः नैरुत्यै भूभृतां लक्ष्म्यै सर्वाण्यैते नमो नमः दुर्गायै दुर्गपाराय सारायै सर्वकारिण्यै ख्यात्यैतदैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सब्धिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सप्ता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु क्षुदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः यादेविसर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाकिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः చితిరూపేణయాకృష్యాభ్యస్థిత జగత్ నమస్తస్యై నమస్తస్యై నమస్తై నమో నమ అపరాజిత స్తోత్రం సంపూర్ణం ఓం శ్రీమాత్రే నమ ఓం నమ శివాయ ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి షేర్ చేయండి అలాగే లావనియాస్ లైఫ్ స్టైల్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి మరో మంచి వీడియోతో కలుస్తాను కీప్ ఆన్ వాషింగ్ లావనియర్స్ లైఫ్ స్టైల్